जय माँ कुलदेवी। यह कोई सामान्य स्तोत्र नहीं, यह है शिव परिवार की संपूर्ण कृपा को आमंत्रित करने वाला दिव्य स्तोत्र। जहाँ शिव है वहीं माता पार्वती की करुणा है, जहाँ कार्तिकेय का तेज है वहीं श्री गणेश का विघ्न विनाशक स्वरूप भी, और जहाँ नंदी का धैर्य है वहाँ संपूर्ण ब्रह्मांड की शांति है। श्रावण में यदि शिव को प्रसन्न करना है तो केवल शिव की नहीं, पूरे शिव कुटुंब की पूजा करें। यह स्तोत्र शिव के उस दिव्य परिवार को समर्पित है जो जीवन में सुख, रक्षा और सिद्धि का अनंत स्रोत है। तो चलिए प्रारंभ करते हैं भगवान शिव का यह दिव्य कल्याणकारी स्तोत्र पाठ। श्री शिव कुटुंब रक्षा स्तोत्रम। शिवं शाश्वतमद्वैतं करुणामृत सागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमा सहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं। भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं। शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमा सहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं। भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं। शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमा सहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः
पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे
कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं। भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं। शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं। भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं। शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं। भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं। शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं
भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं
रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमोत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो कृत्तिवासं महाकायं
नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्ष नः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं
रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। शिवं शाश्वतमद्वैतं करुणामृतसागरं भजामि शरणं देवं कृपया रक्ष मां सदा। उमासहायं जगतां मातरं विश्वपूजितां नमामि पार्वतीं देवीं सौभाग्यं मे प्रयच्छतु। विघ्नेश्वरं गणपतिं सर्वसिद्धिप्रदायकं वन्दे त्वां विनायकं च सौख्यमस्तु निरन्तरं। स्कन्दं वीरं महादेव्याः पुत्रं शौर्यसमन्वितं रक्ष त्वं मे सदा युद्धे कार्यसिद्धिं च देहि मे। नन्दिनं नाथवाहनं भक्तवत्सलमुत्तमं नमामि भक्तनिष्ठं तं रक्षणः सर्वतः प्रभो। कृत्तिवासं महाकायं नीलकण्ठं कृपानिधिं त्रिनेत्रं शूलधारिणं रक्ष मे सच्चिदात्मकं भद्रकालीं महाशक्तिं
दुर्गां दुस्तरनाशिनीं नमामि मातरं देवीं सर्वत्राभयदायिनीं शिवकुटुम्बसमायुक्तं यो नित्यं श्रद्धया पठेत् सर्वदुःखविनिर्मुक्तः सुखं प्राप्नोति मानवः। श्रीशिवरहस्ये श्रीशिवकुटुम्बरक्षास्तोत्रम् श्रीशिवार्पणमस्तु।